स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पति दधातु ओं पयः पृथिव्यां पयो खदिगुपयो दिव्यन्तरिक्षे पयोधाः पयस्पति प्रदिशा शान्तु मह्यम्बा ओं विष्णोरराटमसि विष्णोः सुतेस्थो विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवसि विष्णुर्वेत्वामग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसुः देवता रुद्रा देवता दिया देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता ओं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलिविघ्नाय नमो बलिविघ्नाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः अघोरेभ्यः घोरेभ्यः घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यः यो नमस्ते दुर्गुरुदेवेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवोऽहम् ओं शिवो नाम शिवैतिष्ठे पिता नमस्ते अस्तु मामाहि गुंसीः निवतयाम्यायुखेन्नाद्या या प्रजाननाय राजभोगाय सुब्रजास्वा यशुवीर्याय ओं विश्वानि देव सवितर्दुरितानि बलासुवा यद्भद्रन्तान्नासुवा ओं द्यौः ओं शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओं सर्वेकां वा एका वेदानागुं रसोचत् सामा सर्वेकामेतद्वेदानागुं रसे विखिञ्चति ओं शान्तिः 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 सुशान्तिर्भवतु ओं अनेन रुद्रा अभिषेकर्मणा भवानी शंकर महारुद्र देवता गौरी शंकर देवता प्रियंतां नमः ओं सदाशिवार्पणमस्तु हरिः ओं पापोऽहं पापकर्माहं पापात्मना पापसंभव त्राहि मां पार्वतीनाथ सर्वपापकष्टरोगदुःखदारिद्र्यहरो भव शंकर भगवान की जय।